स्वामी समर्थ। नमस्कार स्वामी भक्तांनो, आज आहे शनिवार आणि शनिवार निमित्त ऐकणार आहोत आपण शनी मंत्र जप। नीलांजनाय समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं तं नमामि शनैश्चरम्। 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 नीलांजनाय समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं। तं नमामि शनैश्चरम्। नीलाञ्जनाय समाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतं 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 तं नमामि शनैश्चरम्।